मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति सूत्रम् आरब्धम्। तत्र अधातुः इति किमर्थं वक्तव्यम् इति चिन्तितमिति मन्ये। अनन्तरं तत्र वर्तते अधातुः अप्रत्ययः इति। अप्रत्ययः इत्यस्ति। अर्थात् अप्रत्ययः इति किमर्थम्? अप्रत्ययः इत्यस्यापि किं कृतवन्तः, यद्यपि आवृत्त्या प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा इति व्याख्यानं कृतवन्तः। तत्र इदानीं प्रत्ययं वर्जयित्वा इति किमर्थमुच्यते इति प्रश्नः। प्रत्ययं वर्जयित्वा इति किमर्थमिति चेत्, यदि प्रत्ययं वर्जयित्वा इति न वदामः तर्हि किं स्यात्, तत्र प्रत्ययस्यापि सुबुत्पत्तिः स्यात्। अर्थात् प्रत्ययः इदानीं सु औजस् इति प्रत्ययः वर्तते, तादृशप्रत्ययस्यापि सुबुत्पत्तिः स्यात् प्रत्ययादपि। किमर्थमिति चेत्, तत्र प्रत्ययं वर्जयित्वा इति नोच्यते, तर्हि प्रत्ययस्यापि अर्थः विद्यते इति अग्रे कथ्यते। प्रत्ययस्य अर्थः विद्यते। तत्र कारकप्रकरणे तावत् प्रातिपदिकार्थलिङ्गपरिमाणवचने प्रथमा कर्मणि द्वितीया इति कर्मार्थः, कर्तृर्थः, सम्प्रदानार्थः इत्यादि तस्यापि अर्थः विद्यते। तथा च स च प्रत्ययः न धातुः, अपि च न सः प्रत्ययान्तः, अपि च सः अर्थवत् शब्दस्वरूपं वर्तते। तत् अर्थवत् शब्दस्वरूपं वर्तते। अतः तत्र किं स्यात्, अनेन सूत्रेण प्रातिपदिकसंज्ञा स्यात्। एवञ्च प्रातिपदिकसंज्ञायां सत्यां तत्र किं स्यात्, अनेन सुबुत्पत्तिः अर्थात् स्वौजसमौट् इत्यादिना सुबुत्पत्तिः अपि स्यात्। तन्निवारणार्थं किं कृतवन्तः, अत्र प्रत्ययं वर्जयित्वा इति व्याख्यानं कृतवन्तः। तथा च इदानीं पूर्वोक्त आपत्तिः नास्ति। कुतः? अधातुः अर्थात् धातुं वर्जयित्वा प्रत्ययं वर्जयित्वा प्रत्ययान्तञ्च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं भवति इति। अतः इदानीं सु इति प्रत्ययस्य प्रातिपदिकसंज्ञा नास्ति। कुतः? प्रत्ययं वर्जयित्वा इत्युक्तत्वात्। तथा च प्रातिपदिकसंज्ञा न भवति इति कृत्वा तत्र समस्या परिहृता भवति इत्यभिप्रायः। अनन्तरं किं भवति, प्रत्ययान्तञ्च वर्जयित्वा इति, तत्र प्रत्ययान्तम् अपि त्यक्त्वा इत्युक्तवन्तः। तत्र प्रत्ययान्तं वर्जयित्वा इति किमर्थम् इति चेत्, यदि केवलं वयं प्रत्ययान्तम् इत्यनुक्त्वा व्याख्यानं कुर्मः चेत् तर्हि सूत्रार्थः एवं भवति, धातुं प्रत्ययं वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति। तथा च एवं सति किं स्यात्, हरिषु इत्यादिषु हरिषु इत्यस्यापि प्रातिपदिकसंज्ञा स्यात्। कुतः? हरिषु इति सप्तम्यन्त पदं तावत् न धातुः, एवमेव प्रत्ययमपि न, अपि तु प्रत्ययान्तं वर्तते। तथा च तत्र प्रत्ययान्तं वर्जयित्वा इति नास्ति इदानीं। तथा च अर्थवत् शब्दस्वरूपं वर्तते इति कृत्वा तत्रापि किं स्यात्, तत्रापि अनेन सूत्रेण प्रातिपदिकसंज्ञा स्यात्। यदि प्रातिपदिकसंज्ञा भवति चेत् तत्रापि सुबुत्पत्तिः स्यात्। हरिषु इत्यादिषु, वनेषु इत्यादिषु, रामेषु इत्यादिष्वपि तत्र प्रातिपदिक सुबुत्पत्तिः भवति इत्यापत्तिः भवति। तन्निवारणार्थं किं कृतवन्तः,
प्रत्ययान्तञ्च वर्जयित्वा इत्युक्तवन्तः। एवमेव अत्र अर्थवत् इति पदं वर्तते। अर्थवत् इति किमर्थमुच्यते इति चेत् यदि अर्थवत् शब्दस्वरूपम् इति न वदामः तर्हि किं स्यात्? तर्हि सूत्रार्थः धातुं प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा अर्थवत् इति नास्ति, शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति। एवञ्च एवं सति किं स्यात्? तर्हि वनम् इत्यत्र वनं धनम् इत्यादि वर्तते। वनं धनम् इत्यादिषु प्रतिवर्णं सुबुत्पत्तिः स्यादित्यापत्तिः। प्रतिवर्णं सुबुत्पत्तिः स्यादिति अर्थात् वनम् इत्यत्र वन इत्यस्ति, वन इत्यत्र नकारात् सुबुत्पत्तिः स्यात्। एवं धनम् इत्यत्र नकारात् सुबुत्पत्तिः स्यात्। कुतः? इदानीं वनम् इत्यत्र एकदेशे विद्यमान वन इत्यस्य अर्थवत् शब्दस्वरूपमिति न दत्तं वर्तते। अतः धातुं प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा शब्दस्वरूपम् इत्युक्ते वन इति शब्दस्वरूपम्। एवं धन इति तस्यापि किं स्यात्? प्रातिपदिकसंज्ञा स्यात्। प्रातिपदिकसंज्ञायां सत्यां तत्र सुबुत्पत्तिः स्यात् इत्यापत्तिः भवति। तन्निवारणार्थम् अर्थवत् इति वक्तव्यं। तत्र वनम् इत्यत्र वन इत्यस्य अर्थः विद्यते, न तु एकदेशे विद्यमान वन इत्यस्य अर्थः विद्यते। अतः तन्निवारणार्थम् अत्र अर्थवत् इत्युक्तं सार्थकम् इति। अत्र वक्ति भोः मास्तु, तत्र चिन्ता मास्तु, प्रातिपदिकसंज्ञा भवति सुबुत्पत्तिः भवति इत्युक्तवन्तः खलु, परन्तु नास्ति तादृश आक्षेपः तत्र। किमर्थं चेत् अत्र पुनः सुबुत्पत्तिः वन धन इत्यस्मात् सुबुत्पत्तिः भवतु इति आक्षेपं कर्तुं न शक्यते। कुतः इति चेत् अग्रे तावत् सुप्रत्ययः विधीयते। सुप्रत्ययविधानकाले तत्र किं वक्ति? तत्र द्वेकयोर्द्विवचनैकवचने बहुषु बहुवचनम् इत्यादि सूत्रम् आगच्छन्ति। तत्र एतानि सूत्राणि यदा आगच्छन्ति तत्र किमुच्यते? द्वेकयोर्द्विवचनैकवचने इत्युक्ते द्वित्वे विवक्षिते, एकत्वे विवक्षिते सति तत्र प्रत्ययः भवति इति। एवं बहुत्वे विवक्षिते सति तत्र बहुवचनप्रत्ययः भवति इति। तथा च वन इत्यस्य तत्र द्वित्वादिकं विवक्षा कर्तुं शक्यते वा? तत्र विवक्षा कर्तुं वन इत्यस्य किं द्वित्वं वर्तते? वन इत्यस्य अर्थः एव नास्ति। तत्रापि अनर्थकस्य द्वित्वं कथं विवक्षितुं शक्यते? एवमेव वन इत्यस्य धन इत्यस्य वा वन इत्यस्य वा बहुत्वं विवक्षा कर्तुं न शक्यते। तथा च तत्र तादृशविवक्षा नास्ति इति कृत्वा तत्र प्रत्ययः न भवति, सुबुत्पत्तिः न भवति। अतः तन्निवारणार्थम् अर्थवत् इति किमर्थं दातव्यम्? अर्थवत् इति मास्तु इत्याक्षेपः। श्रूयते वा भोः? अवगम्यते खलु? प्रतिवर्णम् अर्थात् इदानीं वनम् इत्यत्र वन इत्यस्ति, वा इत्यस्ति, वा इत्यस्यापि स्यात्, वकारोत्तर अकारं त्यक्त्वा व इत्यस्यापि स्यादिति। किमर्थमिति चेत् तत्र किमुक्तवन्तः? इदानीं सूत्रार्थः कः वर्तते? धातुं वर्जयित्वा प्रत्ययं वर्जयित्वा प्रत्ययान्तञ्च वर्जयित्वा शब्दस्वरूपस्य प्रातिपदिकसंज्ञा। अर्थात् इदानीं अर्थवत् शब्दस्वरूपमिति नास्ति, अपि तु किं वर्तते? केवलं धातुं वर्जयित्वा प्रत्ययं उ इति वा वन इति वा धातुः वा अथवा प्रत्ययं वा अथवा प्रत्ययान्तः वा प्रत्ययान्त किमपि नास्ति। अतः तस्यापि किं स्यात्? प्रातिपदिकसंज्ञा। प्रातिपदिकसंज्ञायां सत्यं तत्र किं स्यात्? पुनः सुबुत्पत्तिः स्यात् इत्यापत्तिः। अवगतं वा? अतः तन्निवारणार्थम् अर्थवत् इति वक्तव्यम् इति। परन्तु अर्थवत् इति उच्यते चेत् तदा परिहृतः भवति, तत्र परिहारः भवति।
परन्तु वन इति अर्थवत् शब्दस्वरूपं नास्ति। वन इत्यस्य अर्थः वर्तते, न तु एकदेशे विद्यमान वन इत्यस्य अर्थः विद्यते, एवं खलु? तथा च तत्र सुबुत्पत्तिः स्यादित्यापत्तिः नास्ति इति। भोः, एतादृशसमस्यायाः परिहारार्थं यदि अर्थवत् इति उच्यते तर्हि तदर्थं मास्तु इति। किमर्थमिति चेत् अग्रे तावत् द्वेकयोर्द्विवचनैकवचने बहुषु बहुवचनम् इत्यादि सूत्राणि सन्ति। तत्र किमुच्यते, सुबुत्पत्तिः कदा भवति इत्युक्ते द्विवचनप्रत्ययः तावत् यदा द्वित्वं विवक्ष्यते तदा एव सः प्रत्ययः भवति। यदा बहुत्वं विवक्ष्यते तदा एव तत्र बहुवचनप्रत्ययः, एकत्वं विवक्ष्यते तदा एव तत्र किं भवति, एकवचनप्रत्ययः। तथा च इदानीं वनम् इत्यत्र वन इति एकदेशस्य एकत्वं वा द्वित्वं वा बहुत्वं वा विवक्षां कर्तुं शक्नुवः वा? तत्र नैव। कुतः? तस्य अर्थ एव नास्ति। अनर्थकस्य द्वित्वादिकं कथं विवक्षा कर्तुं शक्यते? तत्र तादृशविवक्षां कर्तुं न शक्नुमः। अतः तत्र सुबुत्पत्तिः स्यात्, तन्निवारणार्थम् अर्थवत् इति आवश्यकम् इति तादृशपदस्य दानम् अनावश्यकम् इति पूर्वपक्षः। अवगतं वा? इदानीं तेन उच्यते, भोः पश्यतु, इदानीं यद्यपि वैयाकरणानां मते अयं विषयः न तु वेदान्तिनां मते, भवतां मध्वसिद्धान्ते तावत् किं भवति, सन्ध्यावन्दनादिषु वदामः खलु, हुंपट्, अस्त्रायपट् इत्यादि शब्दाः वर्तन्ते। श्रूयते? अस्त्रायपट्, हुंपट् इत्यादि शब्दाः वर्तन्ते खलु। तत्र यद्यपि भवतां मते स्यान्नाम, परन्तु वैयाकरणानां मते हुंपट् इत्यस्य अर्थः नास्ति। एवम् अस्त्रायपट् इत्यस्य अर्थः नास्ति। तथा च परन्तु तत्र अनर्थकस्यापि किं कुर्वन्ति, प्रयोगः वर्तते। वेदादिषु सर्वत्रापि प्रयोगः वर्तते। अतः प्रयोगस्य सामञ्जस्यार्थं किं कुर्वन्ति वैयाकरणाः, अस्त्रायपट्, हुंपट् इत्यादिषु पदत्वसम्पादनाय तत्र एकत्वम्, अर्थात् एकत्वस्य तत्र बाधितत्वेपि तत्र किं कुर्वन्ति, सामान्ये एकवचनम् इति उक्त्वा, सामान्ये अर्थात् अर्थः अस्ति वा नास्ति वा किमपि भवतु, सामान्ये तावत् तत्र एकवचनप्रत्ययः भवति इति व्याख्यानं कुर्वन्ति। एवं तथा च तत्र हुंपट् इत्यादि सिद्ध्यर्थं तत्र एकत्वस्य अविवक्षया तत्र सामान्ये एकवचनम् इति एकवचनप्रत्ययः भवति इति वदन्ति। तथा च अत्रापि किं स्यात्, वनम् इत्यत्र एकदेशस्य वन इत्यस्य किं भवति, सामान्य एकवचनम् इति नियमानुसारेण अत्रापि एकवचनप्रत्ययः स्यात्। अवगतं वा? अत्रापि एकवचनप्रत्ययः स्यात्। तन्निवारणार्थं किम् उक्तवन्तः, अर्थवत् शब्दस्वरूपम् इत्युक्तवन्तः। तन्निवारणार्थम् इदानीं वनम् इत्यत्र एकदेशस्य वन इत्यस्य अर्थः नास्ति। अतः तस्य सुबुत्पत्तिः स्यात् इति आक्षेपं कर्तुं न शक्नुमः। अवगतम्? इदानीं पुनः प्रश्नः तत्र, भोः वनम् इत्यत्र तावत् एकदेशस्य वन इत्यस्य सुप्रत्ययः भवति इति। सुप्रत्ययः भवतु नाम का क्षतिः? कुतः इति चेत् वन इत्यस्य सुप्रत्ययः भवति चेत् तत्र सु इत्यत्र उकारः गच्छति, स इति तिष्ठति। स इत्यवस्थायां तत्र किञ्चित् सूत्रं वर्तते, हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हली इति। तथा च हल्न्याभ्यो इति सूत्रेण तावत् हलन्तात्
शब्दात् परे विद्यमान सु इति प्रत्ययस्य लोपः भवति इति तत्र कथ्यते। तथा च तत्र लोपः इत्युक्तत्वात् अत्र सुप्रत्ययः भवति चेदपि लोपः एव भवति। तत्र अस्माकं का क्षतिः? सुबुत्पत्तिः स्यादिति तेन किं रूपान्तरं भवति वा? नास्ति। तथा च अनिष्टरूपादिकमपि न भवति। तदर्थं किमर्थं तत्र सुबुत्पत्तिः भवति तदर्थम् अर्थवती इति दातव्यम् इत्युच्यते इति प्रश्नः। अवगतं वा भोः? इदानीम् एतादृशप्रश्ने कृते पुनः तत्र वदति भोः, यदि तत्र सुप्रत्ययः लुप्तः भवति, भवतु नाम, अनन्तरं किं भवति इत्युक्ते वन इत्यत्र वन इत्यस्य प्रातिपदिकसंज्ञा वर्तते इति कृत्वा नलोपप्रातिपदिकान्तस्य इति सूत्रेण पुनः नकारस्य लोपः स्यात्। तत्र तन्निवारणार्थं किमुक्तवन्तः? अर्थवत् इत्युक्तवन्तः। तथा च इदानीम् अर्थवत् शब्दस्वरूपं नाम वन धन इत्यादिकं न भवति। अतः तत्र सुबुत्पत्तिः स्यादित्यपि आक्षेपः नास्ति इति परिहारः। अवगतम्? एतादृश एवञ्च अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति सूत्रं सम्पूर्णं सञ्जातम्। यद्यपि इदं प्रातिपदिकम् इति महान् संज्ञा एषा महत्संज्ञा। प्रातिपदिकम् इति महत्संज्ञा। तत्र यद्यपि वेदादिष्वपि प्रातिपदिकम् इति शब्दः वर्तते, वैदिकसंज्ञा इत्युच्यते। वेदादिषु प्रातिपदिक इति प्रयोगः वर्तते। अतः वैदिकसंज्ञां कृतवान् महर्षिः इति तत्र वैयाकरणाः मन्यन्ते। एवं भवतु भवतु। अलम् अद्य श्वः तावत् एतत् सूत्रस्यैव चिन्तनं दृष्ट्वा वदतु। भवतु। हरे नमः।